नमस्कार मित्राणि सुप्रभातम। तो अद्य वयं माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं पुनश्च उद्देश्यं विषये चर्चां कुर्मः। पूर्वं वयं संस्कृतशिक्षणस्य उद्देश्यं पुनश्च संस्कृतशिक्षणाय यानि चत्वारि कौशलानि सन्ति एतेषु विषयेषु चर्चां कृतवन्तः। सम्प्रति जानीमः माध्यमिकस्तरे किमर्थं वयं संस्कृतं पाठयामः, तस्य उद्देश्यं किम् अस्ति, महत्त्वं किम् अस्ति। इतोपि तेन सह जानीमः संस्कृतविश्वविद्यालयः पुनश्च संस्कृत एकेडमी विषयः अपि। तर्हि पूर्णरूपेण पश्यन्तु, अन्तिमं पर्यन्तं यदि पश्यन्ति चेत् भवन्तः यत्किमपि शङ्का अस्ति भवतां शङ्कायाः अपि निवारणं भवितुम् अर्हति। प्रतिदिनं प्रातःकाले 8 वयं संस्कृतं पश्यामः, सायङ्काले प्रथमपेपर् मध्ये सामान्यविषयः पश्यामः। अस्तु, इदानीं पश्यामः माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वम् उद्देश्यं विषये। इदानीं शिक्षादानपद्धत्याः प्रथम अन्वितिमध्ये अस्ति संस्कृतशिक्षणं। तत्र संस्कृतशिक्षणस्य सामान्य उद्देश्य महत्त्वं विषये पठितवन्तः। माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं विषये चर्चां कुर्मः। संस्कृतशिक्षायाः सुगमं कौशलम् अर्थात् श्रवणं, वाचनं, पठनं, लेखनम् एतस्मिन् विषये अपि अस्माकं चर्चा पूर्वमेव अभवत्। यदि भवन्तः एतद् वीडियो द्वयं न दृष्टवन्तः तर्हि ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा भवन्तः द्रष्टुम् अर्हन्ति। इदानीं पश्यामः माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं किम् अस्ति। ततः पूर्वं सामान्यरूपेण जानीमः विद्यालयस्तरे अर्थात् माध्यमिकसंस्कृतशिक्षायाः महत्त्वं ज्ञानात् पूर्वं विद्यालयस्तरं प्रारम्भिकसमये जानीमः। विद्यालयस्तरः भवति प्रथमतः कुत्रचित् दशमी अथवा कुत्रचित् द्वादशी कक्षापर्यन्तं भवति। तत्र माध्यमिक इत्युक्ते भवति षष्ठी, सप्तमी, अष्टमी। माध्यमिक इत्युक्ते षष्ठी, सप्तमी, अष्टमी कक्षायाः छात्राणां कृते भवति माध्यमिकस्तरः। अन्यथा प्रथमतः पञ्चमीपर्यन्तं प्राथमिकस्तरः भवति। प्राथमिक अनन्तरम् आगच्छति माध्यमिक। माध्यमिक अर्थात् सप्तमी, अष्टमी, षष्ठी, सप्तमी, अष्टमी कक्षा इति भवति। अनन्तरम् उच्चमाध्यमिक अर्थात् नवमी, दशमी कक्षायाः छात्राणां कृते वयम् उच्चमाध्यमिकविद्यालयः इति वदामः। अग्रे पश्यामः, किञ्चित् जानीमः संस्कृत आयोगानां विषये। माध्यमिकस्तरे संस्कृतशिक्षणस्य अभिप्रायज्ञानात् पूर्वं वयं जानीमः किमर्थं माध्यमिक क्षेत्रे संस्कृतम् आगच्छति, किमर्थं प्राथमिकस्तरे संस्कृतं नास्ति, उच्चमाध्यमिकक्षेत्रे संस्कृतं नास्ति, केवलं किमर्थं माध्यमिकः इति केवलं किमर्थम् अस्ति, एतस्मिन् विषये जानीमः। 1956-57 तमे वर्षे भारतसर्वकारः, केन्द्रसर्वकारः संस्कृत आयोगस्य निर्माणं करोति। तत्र सुनीता चटर्जी महोदयः संस्कृत आयोगस्य मुख्यः आसीत्। इतोपि पुनः मुदालियर् आयोगस्य अपि निर्माणं भवति। मुदालियर् आयोगः अपि 1952-53 तमे वर्षे आसीत्। पुनश्च कोठारी आयोगः 1964-65 तमे वर्षे। विश्वविद्यालय आयोगः 1948 तमे वर्षे। विश्वविद्यालय अनुदान आयोगः 1953 तमे वर्षे आसीत्। एते सर्वे आयोगानां विषये अस्ति। इदानीं पश्यन्तु संस्कृत आयोगस्य किं कार्यम् आसीत्, किमर्थं माध्यमिकस्तरे संस्कृतशिक्षाम् आगच्छति। संस्कृत आयोगः 1956-57 तमे वर्षे एव निर्माणं भवति। केन्द्रसर्वकारः एव संस्कृत आयोगस्य निर्माणं करोति। तस्य कारणं किम् आसीत् न, सर्वभारतीयस्तरे संस्कृतशिक्षायाः विकासनिमित्तं संस्कृत आयोगस्य निर्माणम् अभवत्। तस्य आयोगस्य मुख्यः आसीत् डॉक्टर सुनीत कुमार चटर्जी महोदयः। एतस्य आयोगस्य अध्यक्षः आसीत्। आयोगे 9 सदस्याः आसन्, अर्थात् यत् संस्कृत आयोगः आसीत् तत्र 9 सदस्याः आसन्। आयोगः 12 अध्यायात्मकपत्रं ददाति। सम्पूर्णं भारतवर्षं सः भ्रमति। आयोगः विभिन्नं स्थानं प्रति गच्छति। तत्र गत्वा आयोगः 12 अध्यायात्मकम् एकं पत्रं केन्द्रसर्वकाराय ददाति। तत्र सः वदति माध्यमिकस्तरे संस्कृतशिक्षाविषये 3 अध्याये लिखितं भवति। अतः सः किं करोति, सम्पूर्णभारतभ्रमणात् परं ते सर्वे सदस्याः जानन्ति यत् संस्कृतशिक्षायाः आवश्यकता कस्मिन् क्षेत्रे अधिकाधिका भवति। प्राथमिकस्तरे न भवति, यतोहि प्राथमिकस्तरे बालाः मातृभाषां पठन्ति, अतः प्राथमिकस्तरे संस्कृतं ते उपस्थापयितुं न वदन्ति। पुनश्च उच्चमाध्यमिकस्तरे अपि न वदन्ति, यतोहि उच्चमाध्यमिकस्तरे यदि कस्यचित् बालस्य
प्राथमिकस्तरे अथवा माध्यमिकस्तरे यदि भाषाज्ञानं न भवति तर्हि उच्चमाध्यमिकस्तरे भाषाज्ञानं यदि पाठयामः तर्हि समस्या भवति। अतः संस्कृत आयोगः माध्यमिकस्तरे संस्कृतशिक्षां पाठयितुं स्वस्य तृतीय अध्याये एव तत्र वदति। इतोपि ततः पूर्वं संस्कृत आयोग माध्यमिकशिक्षा आयोगः अपि तत्र 1952-53 तमे मुदालियर् आयोगस्य निर्माणं भवति। मुदालियर् आयोगः अपि संस्कृतं माध्यमिकस्तरे पाठनाय अपि वदति। अनन्तरं संस्कृत आयोगस्य निर्माणं भवति। संस्कृत आयोगस्य निर्माणस्य मूलम् उद्देश्यमासीत् अथवा मूलभित्तिभूमिः आसीत् मुदालियर् आयोगः। मुदालियर् आयोगः एव संस्कृत आयोगस्य निर्माणाय एव सर्वकारं वदति। पश्यामः माध्यमिकस्तरेषु संस्कृतशिक्षणस्य उद्देश्यानि कानि सन्ति। ज्ञातवन्तः वयं संस्कृतशिक्षणाय सर्वभारतीयस्तरे माध्यमिकस्तरे किमर्थं संस्कृतं पाठयन्ति नाम तस्य मुख्यं मूलपृष्ठभूमिः आसीत् संस्कृत आयोगः। संस्कृत आयोगः एव संस्कृतं माध्यमिकस्तरे पाठनाय केन्द्रसर्वकारं वदति। तदनन्तरम् एव माध्यमिकस्तरे अर्थात् कक्षा 6, 7, 8 कक्षायां छात्राणां कृते वयं संस्कृतं पाठयामः। अग्रे पश्यामः संस्कृतभाषायाः उद्देश्यानि कानि सन्ति माध्यमिकस्तरे संस्कृतपाठनस्य। संस्कृतभाषायाम् अभिरुचि उत्पादनं भवति, नाम संस्कृतभाषाक्षेत्रे छात्राणां रुचि उत्पादनं। पुनश्च श्लोकानां वाक्यानां च पठने स्पष्ट उच्चारणे कौशलसम्पादनं। यानि संस्कृतश्लोकानि वाक्यानि सन्ति तानि पठितुम् अपि स्पष्ट उच्चारणाय अपि व्यवस्था करणीया। संस्कृतभाषायाः सरलकठिनश्लोकानां गति यति लय न च गाने पठने दक्षता उत्पादनं। संस्कृतश्लोके अपि महत्त्वम् अस्ति, अतः संस्कृतश्लोकानां गानाय श्लोकम् अर्थात् श्लोकं भवतु, सुभाषितं भवतु, प्रहेलिका भवतु, या यत्किमपि भवतु तत्सर्वं गति यति लयेन सह पठित्वा दक्षता उत्पादनाय अपि तत्र वक्तव्यं। नाम पाठनस्य एकं लक्ष्यमस्ति, उद्देश्यमस्ति अस्माकं। संस्कृतभाषायाः सरलसाहित्येन सह परिचयसम्पादनं। संस्कृतस्य यद् सरलसाहित्यमस्ति तेन सह अपि किञ्चित् सामान्यपरिचयप्रदानं। विभिन्नकविभिः विरचित गद्यपद्यमध्ये तुलनात्मकज्ञानं सम्पादनम्। अर्थात् भाषा अस्माकं संस्कृतकविः वर्तते, पुनः कालिदासः अस्ति। उभयोः रचनासु कीदृशी प्रभेदः अस्ति तस्मिन् विषये ज्ञानप्रदानम्। आध्यात्मिकज्ञानेन सह लौकिकज्ञानसम्पादनम्। आध्यात्मिकज्ञानसृष्टिः भविष्यति, अनन्तरं लौकिकज्ञानमपि तेषां कृते वयं प्रयच्छामः। महत्त्वपूर्णश्लोकानां गद्यखण्डानां च कण्ठस्थीकरणे प्रेरणाप्रदानं। ये अस्माकं महत्त्वपूर्णसुभाषितानि भवन्तु अथवा उत्तमगद्यखण्डाः भवन्तु तेषां विषये अपि कण्ठस्थीकरणाय अपि प्रेरणा वयं दद्मः। अत्यन्तसरलेन अत्र लिखितम् अस्ति, अतः एतेषां व्याख्यानमपि अहं न करोमि। संस्कृतसाहित्ये स्थितानि सरलानि वाक्यानि परिच्छेदानि च मातृभाषायां स्थितानि सरलानि वाक्यानि परिच्छेदानि च संस्कृतभाषायाम् अनुवादं करणम्। अन्यमेकं लक्ष्यम् इतोपि भवति। संस्कृतभाषायां यः वाक्यम् अस्ति अथवा अनुच्छेदः अस्ति तम् अनुच्छेदम् अथवा तं वाक्यं मातृभाषां प्रति अनुवादं। पुनश्च मातृभाषायां यद् अनुच्छेदं वाक्यम् अस्ति तद् वाक्यं अनुच्छेदं संस्कृतभाषायां अनुवादक्षेत्रे अपि छात्राणां यथा ज्ञानं भविष्यति तथैव अपि अस्माकं लक्ष्यं तत्र दातव्यं। कल्पनाशक्तेः सर्जनाशक्तेः च सम्बन्धनं। यद् अस्माकं कल्पनाशक्तिः अस्ति पुनश्च सर्जनार्थात् रचनाशक्ति उभयोः क्षेत्रे अपि अस्माकं ज्ञानवर्धनं करणीयं। सरलसंस्कृते भाषणस्य क्षमता सम्पादनं। ते यथा सरलसंस्कृतेन वदिष्यन्ति तदर्थमपि अस्माकं प्रयत्नं करणीयम्। एतदपि अस्माकम् उद्देश्यमस्ति। इतोपि वयं छात्राणां संस्कृतस्य विकासनिमित्तं कक्षायाः पूर्वं ईश्वरवन्दना अर्थात् ईश्वरवन्दना, प्रहेलिका, भाषणस्पर्धा, भाषाक्रीडा इत्यादि अपि कृत्वा छात्राणां संस्कृत भाषणक्षेत्रे अपि विकासं कर्तुं वयं समर्थाः भवामः। इदानीं पश्यामः एतत्तु आसीदेव संस्कृतशिक्षणस्य उद्देश्यं किम् आसीत्। शिक्षाक्षेत्रे आयोगानां योगदानम्। अर्थात् संस्कृतशिक्षाक्षेत्रे ये शिक्षा आयोगाः आसन् तेषां किं योगदानम् आसीत्।
प्रारम्भिकसमये अस्ति राधाकृष्णन् आयोगः अर्थात् यूनिवर्सिटी आयोगः, विश्वविद्यालय आयोगः। 1948-49 तमे वर्षे तस्य आयोगस्य निर्माणं भवति। अग्रे अस्ति माध्यमिकशिक्षा आयोगः 1952-53 तमे वर्षे आसीत्। डॉक्टर लक्ष्मीस्वामी मुदालियर् आयोगः अर्थात् माध्यमिकशिक्षा आयोग इति कदाचित् प्रश्नः आगच्छति, कदाचित् मुदालियर् आयोगः अपि प्रश्नः आगच्छति। अतः मुदालियर् आयोग इति कथनस्य मुदालियर् महोदयस्य नाम्ना एव मुदालियर् आयोगः अस्ति। राधाकृष्ण आयोगस्य अपि अपरं नाम अस्ति विश्वविद्यालय आयोगः इति। अतः एतत् सर्वं पर्यायवाचि शब्दान् अपि भवन्तः किञ्चित् स्मरणे स्थापयन्तु। अग्रे अस्ति कोठारी आयोगः 1964-66 तमे वर्षे DS कोठारी महोदयस्य नाम्ना एव एषः आयोगः अस्ति। अतः भवन्तः सर्वे एतत् सर्वमपि स्मरणे स्थापयन्तु। एतेषाम् आयोगानाम् अपि संस्कृतशिक्षायाः विकासाय अपि महत् योगदानम् अस्ति। राधाकृष्णन् आयोगः 1948-49 तमे वर्षे विश्वविद्यालये संस्कृतं पाठनाय एव प्रेरणां प्रददाति, तत्रापि वदति। मुदालियर् आयोगः एव संस्कृत आयोगस्य निर्माणाय माध्यमिकस्तरे संस्कृतशिक्षां प्रचलनाय एव वदति। एवं प्रकारेण एव आयोगाः अस्माकं संस्कृतशिक्षायाः विकासाय अपि कार्यं कुर्वन्ति। सम्प्रति पश्यामः उत्कलप्रदेशे संस्कृतस्य स्थितिः का अस्ति। अस्माकम् उत्कलप्रदेशे कक्षा 6-7 अर्थात् माध्यमिकस्तरे अनिवार्यविषयरूपेण संस्कृतं पाठयन्ति। एषा पद्धतिः कदा प्रारब्धा? 2010 तमे वर्षे अर्थात् 2010 तमे वर्षे एव संस्कृतशिक्षाम् अनिवार्यविषयत्वेन माध्यमिकस्तरे पाठनस्य प्रारम्भः जातः। ततः पूर्वं केवलम् 8मी कक्षायाः छात्राणां कृते एव संस्कृतम् अनिवार्यविषयः आसीत्, किन्तु इदानीं 6-7 कक्षायाः छात्राणां कृते संस्कृतम् अनिवार्यविषयः अस्ति। 8मी 9मी 10मी कक्षायाः छात्राणां कृते संस्कृतं वैकल्पिकविषयत्वेन संस्कृतम् अस्ति। यदा सर्वकारः 2010 तमे वर्षे एव संस्कृतं माध्यमिकस्तरे अनिवार्यं करोति, अनन्तरं 2012 तमे वर्षे पुनः, यतोहि ततः पूर्वं संस्कृतशिक्षकाणां प्रशिक्षणाय उत्कलप्रदेशे कापि व्यवस्था न आसीत्। ततः 2010 तमे वर्षे एव श्रीजगन्नाथसंस्कृतविश्वविद्यालये शिक्षाशास्त्रविभागस्य अपि प्रारम्भं भवति। एकवर्षात्मक आसीत्, अनन्तरं परवर्ती समये वर्षद्वयात्मक एव शिक्षाशास्त्रे अपि अभवत्। इतोपि अस्ति NCERT, जानन्ति एव, 1 सेप्टेम्बर् 1961, CBSE 3 नवेम्बर् 1962, NCERT मध्ये संस्कृतं माध्यमिकस्तर अर्थात् कक्षा 6, 7, 8 छात्राणां कृते अनिवार्यम् अस्ति। पुनश्च 9मी 10मी श्रेणी छात्राणां कृते तत्र वैकल्पिकविषयत्वेन तत्र संस्कृतं भवति। CBSE NCERT समाना अस्ति। NCERT 1995 अर्थात् शिक्षकप्रशिक्षणसंस्था भवति। SCERT 15 जनवरी 1990 अर्थात् ओडिशा सर्वकारपक्षे एव एतस्य निर्माणं सञ्जातः एव। एतदासीत् उत्कले एव संस्कृतस्य विषये। अग्रे पश्यामः विश्वविद्यालये, कस्य विश्वविद्यालय? संस्कृतविश्वविद्यालयानां विषये एव सामान्य, पुनश्च संस्कृत एकाडेमी विषये अपि जानीमः। क्रमानुसारेण गच्छामः, सर्वपुरातनतः नूतनं पर्यन्तं जानीमः। कदाचित् अपि प्रश्नः भवितुम् अर्हति, कति संस्कृतविश्वविद्यालयाः सन्ति भारते? तत्र वयं वक्तुं समर्थः 18 संस्कृतविश्वविद्यालयाः सन्ति। अस्माकं भारते 18 संस्कृतविश्वविद्यालयाः सन्ति। तेषु 3 विश्वविद्यालयाः केन्द्रीयसंस्कृतविश्वविद्यालयः, एकः भवति 3 केन्द्रीयः, एकः मान्यताप्राप्तः अर्थात् डीम्ड यूनिवर्सिटी, अन्ये अवशिष्टाः 14 विश्वविद्यालयाः प्रादेशिकविश्वविद्यालयाः वर्तन्ते। 3 केन्द्रीयः, एकः विश्वविद्यालयः मान्यताप्राप्तः, 14 विश्वविद्यालयाः, अन्ये ये 14 विश्वविद्यालयाः सन्ति ते राज्यसर्वकारस्य अनुदानप्राप्तविश्वविद्यालयाः वर्तन्ते। इदानीं पश्यामः कस्य विश्वविद्यालयस्य निर्माणं कदा अभवत्, पुनश्च स विश्वविद्यालयः कुत्र अस्ति। यत् एतस्मात् सन्दर्भात् अपि प्रश्नः भवितुम् अर्हति। प्रारम्भिकसमये पश्यन्तु, सम्पूर्णानन्दसंस्कृतविश्वविद्यालयः यत् इदानीम् अस्ति, सम्पूर्णानन्दसंस्कृतविश्वविद्यालयः पूर्वम् आसीत् एव गवर्नमेंट संस्कृत कॉलेज इति आसीत् एव। एतस्य विश्वविद्यालयस्य निर्माणं 1791 तमवर्षे, सर्वपुरातन विश्वविद्यालयः भवति। कुत्र अस्ति? वाराणसी नगरे, उत्तरप्रदेशस्य वाराणसी नगरे
एषः विश्वविद्यालयः इदानीम् अस्ति। पूर्वम् एषः विश्वविद्यालयः संस्कृत गवर्नमेंट संस्कृत कॉलेज रूपेण आसीत्, किन्तु परवर्ती समये विश्वविद्यालयं प्रति परिवर्तनम् अभवत्। पुणे संस्कृत कॉलेज इदानीं डेक्कान् कॉलेज नाम्ना अपि प्रसिद्धः अस्ति। पुणे अस्ति, पुणे नगरे एव अस्ति, महाराष्ट्रप्रदेशे अस्ति, डीम्ड यूनिवर्सिटी एव वर्तते। अग्रिमे अस्ति एतस्य अपि निर्माणं 1821 तमवर्षे एव सञ्जातः पुणे संस्कृत कॉलेज। 1824 तमवर्षे दि संस्कृत कॉलेज एंड यूनिवर्सिटी कोलकाता, इदानीं कोलकाता नगरे एव अस्ति, वेस्ट बेंगाल मध्ये अस्ति, अर्थात् पश्चिमबङ्गे अस्ति इदानीं विश्वविद्यालयः। माड्रास् संस्कृत कॉलेज चेन्नै नगरे अस्ति, तमिळ्नाडु प्रदेशे वर्तते, किन्तु एतद् इदानीं कॉलेज नाम्ना एव तत्र अस्ति। इदानीं पर्यन्तम् एतद् विश्वविद्यालये परिवर्तनं न अभवत्। 1906 तमवर्षे एतस्य निर्माणं जातम्। बिहारप्रदेशस्य महत्त्वपूर्णविश्वविद्यालयः अत्यन्तः भवति, बहु पुरातनविश्वविद्यालयः कामेश्वर सिंह दरभङ्गा संस्कृतविश्वविद्यालयः दरभङ्गा इति स्थाने अस्ति, बिहारप्रदेशे वर्तते। विश्वविद्यालयः सञ्जातः 1961 तमवर्षे एव एतस्य निर्माणं जातम्। अग्रे अस्ति नेशनल संस्कृत यूनिवर्सिटी, पूर्वमासीत् राष्ट्रीय संस्कृत विद्यापीठ तिरुपति इति आसीत्, इदानीं नेशनल संस्कृत यूनिवर्सिटी तिरुपति नगरे अस्ति, आन्ध्रप्रदेशे वर्तते, इदानीं सेंट्रल संस्कृत यूनिवर्सिटी अभवत्। एतस्य निर्माणं 1962 तमे जातः, किन्तु परवर्ती समये 2020 तमवर्षे एव एतद् संस्कृतविश्वविद्यालये एव परिवर्तनं केन्द्रीय संस्कृतविश्वविद्यालयरूपेण परिवर्तनं जातम्। 1962 तमे वर्षे श्री लाल बहादुर शास्त्री नेशनल संस्कृत विश्वविद्यालयस्य निर्माणं जातं, नवदेहल्याम् एतदस्ति, पुनश्च एतद् देहली प्रदेशे एव एतद् वर्तते, इदानीं केन्द्रीय विश्वविद्यालयः जातः, तथैव 2020 तमे वर्षे एव। अग्रे अस्ति सेंट्रल संस्कृत यूनिवर्सिटी, नवदेहल्यां वर्तते, 1970 तमे वर्षे एव एतत् जातम्। एतस्य निर्माणं इदानीम् एतत् सेंट्रल संस्कृत यूनिवर्सिटी रूपेण एव परिचितः अस्ति। एतस्य परिसरः अपि भारतं सर्वत्र वर्तते। अग्रिमे अस्ति श्री जगन्नाथ संस्कृत विश्वविद्यालयः, पूरी नगरे अस्ति, ओडिशा प्रदेशे वर्तते। 1981 तमवर्षे एतत् सर्वे स्मरणे स्थापयन्तु, एतद् यतोहि महत्त्वपूर्णं भवति, यतोहि उत्कलप्रदेशे अस्ति, अतः एतस्मात् सन्दर्भात् प्रश्नः भवितुम् अर्हति। जगन्नाथ विश्वविद्यालयस्य निर्माणं कदा अभवत्? 1981 तमवर्षे एव अभवत्। राज्यसर्वकारीय विश्वविद्यालयः एव वर्तते। अग्रे अस्ति श्री शंकराचार्य विश्वविद्यालय संस्कृत कल्हाडी एर्नाकुलम् इति स्थाने अस्ति, केरलप्रदेशे। एतस्य निर्माणं 1993 तमे वर्षे एव सञ्जातः। तदनु अस्ति महाराष्ट्रप्रदेशे नागपुर इति शहरे कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयः रामटेक, एतस्य निर्माणं 1997 तमे वर्षे सञ्जातः। पुनः अस्ति जगद्गुरु रामानन्दाचार्य संस्कृत विश्वविद्यालयः, राजस्थान प्रदेशे एव अस्ति, जयपुर नगरे राजस्थान प्रदेशे अस्ति। एतस्य निर्माणं 2001 तमवर्षे एव अभवत्। पुनश्च उत्तराखण्ड संस्कृत विश्वविद्यालयः हरिद्वार इति स्थाने एव वर्तते, उत्तराखण्डप्रदेशे वर्तते। एतस्य निर्माणं 2005 तमवर्षे एव अभवत्। श्री सोमनाथ संस्कृत विश्वविद्यालयः वाराणसी, क्षम्यतां वाराणसी नास्ति, श्री सोमनाथ विश्वविद्यालयः सोमनाथ इति नगरे अस्ति, गुजरात प्रदेशे वर्तते। एषः विश्वविद्यालयः अपि इदानीं एषः अपि विश्वविद्यालयरूपेण अस्ति, 2005 तमवर्षे एव सञ्जातः। पुनश्च 2006 तमवर्षे श्री वेंकटेश वैदिक विश्वविद्यालयः तिरुपतिनगरे अस्ति, आन्ध्रप्रदेशे अस्ति। 2006 तमे वर्षे तस्य निर्माणं जातम्। इतोपि अस्ति 2008 तमवर्षे महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालयः उज्जैनी मध्ये अस्ति, मध्यप्रदेशे वर्तते। पुनश्च अस्ति 2011 तमे वर्षे कर्नाटक संस्कृत विश्वविद्यालयः बेङ्गलूरु कर्नाटकप्रदेशे एव अस्ति। पुनः अस्ति कुमारवर्मा संस्कृत विश्वविद्यालयः, 2011 तमे वर्षे एव एतस्य निर्माणं जातम्, आसाम प्रदेशे एव अस्ति। अग्रे अस्ति महर्षि वाल्मीकि संस्कृत विश्वविद्यालयः, हरियाणा प्रदेशे अस्ति।
इतोपि एतान् 18 महाविद्यालयान् अतिरिच्य अन्यानि अपि विश्वविद्यालयानि सन्ति, यथा त्रिभुवनसंस्कृतविश्वविद्यालयः काठमाण्डु नेपाल्, महर्षि महेश योगी वैदिक विश्वविद्यालयः जावलीपुरं मध्यप्रदेशः, देवसंस्कृतविश्वविद्यालयः हरिद्वार उत्तराखण्डः, श्री चंद्रशेखर सरस्वती संस्कृतविश्वविद्यालयः काञ्चीपुरं तमिल्नाडु। एतेषु स्थानेषु अपि संस्कृतं वर्तते। अत्र स्थानेषु अपि संस्कृतं वर्तते। पुनश्च संस्कृतस्य पठनं पाठनम् एतेषु स्थानेषु भवति। अतः एतस्मात् सन्दर्भात् अपि कदाचित् प्रश्नः भवितुम् अर्हन्ति। एकाडेमी विषये अपि चिन्तयामः चेत् दिल्ली संस्कृत एकाडेमी, उत्तरप्रदेश संस्कृत एकाडेमी, पुनश्च उत्तराखण्ड संस्कृत एकाडेमी इत्यादयः अपि सन्ति। राजस्थान संस्कृत एकाडेमी एते अपि सन्ति खलु संस्कृतस्य विकासाय अपि कार्यं सर्वदा कुर्वन्तः सन्ति। इतोपि केवलम् उत्तरप्रदेशे हिमाचलप्रदेशे पुनश्च उत्तराखण्डप्रदेशे संस्कृतं द्वितीय राजकीयभाषारूपेण व्यवहारं भवति, अन्यथा भारतं सर्वत्र तृतीयभाषारूपेण एव व्यवहारं भवति। एतदेव आसीत् अस्माकम् अद्यतनविषयः। संस्कृतमाध्यमिकस्तरे संस्कृतशिक्षणस्य उद्देश्यं, महत्त्वं, पुनश्च संस्कृतविश्वविद्यालयः, संस्कृत एकाडेमी च। पुनः वयं मिलामः अग्रिमदिवसे। तत्र वयम् इतोपि संस्कृतशिक्षणस्य पद्धतीनां विषये चर्चां कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः।